प्रिय भक्तों, आषाढ़ गुप्त नवरात्रि का छठवां दिन देवी कात्यायनी को समर्पित है। देवी के इस स्वरूप की पूजा योद्धा के रूप में की जाती है। इस स्वरूप में माँ कात्यायनी दुष्टों दुराचारियों का अंत करती हैं और अपने भक्तों का कल्याण करती हैं। अतः आइए बड़े ही श्रद्धापूर्वक हम सभी माँ की स्तुति करते हैं। श्री देवी कात्यायनी स्तोत्रम्। नमस्ते त्रिजगद्वन्द्ये संग्रामे जयदायिनी, प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी, दुष्टजृम्भिणि संग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्वस्थिता, दुष्टं संहर संग्रामे जयं देहि नमोऽस्तु ते। रडप्रिये रक्तभक्षे मांसभक्षणकारिणी, प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे, ये त्वां स्मरन्ति दुर्गेशि तेषां दुःखहरा भव। त्वत्पादपङ्कजाद्दैन्यं नमस्ते शरणप्रिये, विनाशयरणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्य विक्रमे चिन्त्य रूपसौन्दर्यशालिनी, अचिन्त्य चरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं, नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये महिषासुरमर्दिनी, शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी, संग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षि रक्तदशने रक्तचर्चितगात्रके, रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी, जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा, रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी, प्रसीद जगतां मातर जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी, निपातयरणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे, संग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। नमस्ते त्रिजगद्वन्द्ये संग्रामे जयदायिनी, प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी, दुष्टजृम्भिणि संग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्वस्थिता, दुष्टं संहर संग्रामे जयं देहि नमोऽस्तु ते। रणप्रिये रक्तभक्षे मांसभक्षणकारिणी प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेशी तेषां दुःखहरा भव। त्वत्पादपङ्कजादैन्यं नमस्ते शरणप्रिये विनाशय रणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्यविक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्यचरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये महिषासुरमर्दिनी शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी सङ्ग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षिरक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीद जगतां मातर जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी निपातय रणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे सङ्ग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। नमस्ते त्रिजगद्वन्द्ये सङ्ग्रामे जयदायिनी प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी दुष्टजृम्भिणि सङ्ग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्वस्थिता दुष्टं संहर सङ्ग्रामे जयं देहि नमोऽस्तु ते। रणप्रिये रक्तभक्षे मांसभक्षणकारिणी प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेशी तेषां दुःखहरा भव। त्वत्पादपङ्कजादैन्यं नमस्ते शरणप्रिये विनाशय रणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्यविक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्यचरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये। महिषासुरमर्दिनी शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी संग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षि रक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीद जगतां मातर जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी निपातय रणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे संग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। नमस्ते त्रिजगद्वन्द्ये संग्रामे जयदायिनी प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी दुष्टजृम्भिणि संग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्ववस्थिता दुष्टं संहर संग्रामे जयं देहि नमोऽस्तु ते। रडप्रिये रक्तभक्षे मांसभक्षणकारिणी प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेशि तेषां दुःखहरा भव। त्वत्पादपङ्कजाद्दैन्यं नमस्ते शरणप्रिये विनाशय रणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्य विक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्य चरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये महिषासुरमर्दिनी शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी संग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षि रक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीद जगतां मातर। जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी निपातय रणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे संग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। नमस्ते त्रिजगद्वन्द्ये संग्रामे जयदायिनी प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी दुष्टजृम्भिणि संग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्वस्थिता दुष्टं संहर संग्रामे जयं देहि नमोऽस्तु ते। रडप्रिये रक्तभक्षे मांसभक्षणकारिणी प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेशि तेषां दुःखहरा भव। त्वत्पादपङ्कजाद्दैन्यं नमस्ते शरणप्रिये विनाशय रणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्य विक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्यचरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये महिषासुरमर्दिनी शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी संग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षिरक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीद जगतां मातर जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी निपातय रणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे संग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। नमस्ते त्रिजगद्वन्द्ये संग्रामे जयदायिनी प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी दुष्टजृम्भिणि संग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्वस्थिता दुष्टं संहर संग्रामे जयं देहि नमोऽस्तु ते। रडप्रिये रक्तभक्षे। मांसभक्षणकारिणी प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेशि तेषां दुःखहरा भव। त्वत्पादपङ्कजादैन्यं नमस्ते शरणप्रिये विनाशय रणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्य विक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्यचरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये महिषासुरमर्दिनी शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी सङ्ग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षि रक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीद जगतां मातर जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी निपातय रणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे सङ्ग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। नमस्ते त्रिजगद्वन्द्ये सङ्ग्रामे जयदायिनी प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी दुष्टजृम्भिणि सङ्ग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्ववस्थिता दुष्टं संहर सङ्ग्रामे जयं देहि नमोऽस्तु ते। रडप्रिये रक्तभक्षे मांसभक्षणकारिणी प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेशि तेषां दुःखहरा भव। त्वत्पादपङ्कजादैन्यं नमस्ते शरणप्रिये विनाशय रणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्यविक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्यचरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये महिषासुरमर्दिनी। शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी संग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षि रक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीद जगतां मातर जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी निपातय रणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे संग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। नमस्ते त्रिजगद्वन्द्ये संग्रामे जयदायिनी प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी दुष्टजृम्भिणि संग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्वस्थिता दुष्टं संहर संग्रामे जयं देहि नमोऽस्तु ते। रडप्रिये रक्तभक्षे मांसभक्षणकारिणी प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेशि तेषां दुःखहरा भव। त्वत्पादपङ्कजादैन्यं नमस्ते शरणप्रिये विनाशय रणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्य विक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्य चरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये महिषासुरमर्दिनी शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी संग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षि रक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीद जगतां मातर जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी निपातय रणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे सङ्ग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। नमस्ते त्रिजगद्वन्द्ये सङ्ग्रामे जयदायिनी प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी दुष्टजृम्भिणि सङ्ग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्वस्थिता दुष्टं संहर सङ्ग्रामे जयं देहि नमोऽस्तु ते। रडप्रिये रक्तभक्षे मांसभक्षणकारिणी प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेशि तेषां दुःखहरा भव। त्वत्पादपङ्कजाद्दैन्यं नमस्ते शरणप्रिये विनाशय रणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्यविक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्यचरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये महिषासुरमर्दिनी शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी सङ्ग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षिरक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीद जगतां मातर जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी निपातय रणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे सङ्ग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। नमस्ते त्रिजगद्वन्द्ये सङ्ग्रामे जयदायिनी प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी दुष्टजृम्भिणि सङ्ग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्वस्थिता दुष्टं संहर सङ्ग्रामे जयं देहि नमोऽस्तु ते। रडप्रिये रक्तभक्षे मांसभक्षणकारिणी। प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेशि तेषां दुःखहरा भव। त्वत्पादपङ्कजाद्दैन्यं नमस्ते शरणप्रिये विनाशय रणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्यविक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्यचरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये महिषासुरमर्दिनी शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी सङ्ग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षिरक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीद जगतां मातर जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी निपातय रणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे सङ्ग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। नमस्ते त्रिजगद्वन्द्ये सङ्ग्रामे जयदायिनी प्रसीद विजयं देहि कात्यायनि नमोऽस्तु ते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी दुष्टजृम्भिणि सङ्ग्रामे जयं देहि नमोऽस्तु ते। त्वमेका परमा शक्तिः सर्वभूतेष्ववस्थिता दुष्टं संहर सङ्ग्रामे जयं देहि नमोऽस्तु ते। रडप्रिये रक्तभक्षे मांसभक्षणकारिणी प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तु ते। खट्वाङ्गासिकरे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेशि तेषां दुःखहरा भव। त्वत्पादपङ्कजाद्दैन्यं नमस्ते शरणप्रिये विनाशय रणे शत्रून् जयं देहि नमोऽस्तु ते। अचिन्त्यविक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्यचरिते चिन्त्ये जयं देहि नमोऽस्तु ते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तु ते। महिषासृक्प्रिये सङ्ख्ये महिषासुरमर्दिनी शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तु ते। प्रसन्नवदने चण्डी चण्डासुरमर्दिनी संग्रामे विजयं देहि शत्रून् जहि नमोऽस्तु ते। रक्ताक्षि रक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोऽस्तु ते। निशुम्भशुम्भहन्त्री विश्वकर्तृसुरेश्वरी जहि शत्रून् रणे नित्ये जयं देहि नमोऽस्तु ते। भवान्येतज्जगत्सर्वं त्वं पालयसि सर्वदा रक्ष विश्वमिदं मातर हत्वैतान् दुष्टराक्षसान्। त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीद जगतां मातर जयं देहि नमोऽस्तु ते। दुर्वृत्तवृन्ददमनी सद्वृत्तपरिपालिनी निपातय रणे शत्रून् जयं देहि नमोऽस्तु ते। कात्यायनी जगन्मातः प्रपन्नार्तिहरे शिवे संग्रामे विजयं देहि भयेभ्यः पाहि सर्वदा। इति श्रीमहाभागवते महापुराणे श्रीरामकृता कात्यायनी स्तुतिः सम्पूर्णम्।